अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। वाक्यकारं वररुचिं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्तते अर्थभावेन प्रक्रिया जगतो यतः। इदानीं वयं ह्यः तत्र अपभ्रंशस्य विषयः अस्माभिः आरब्धः। ह्यस्तनवर्गस्य विषयः सः आसीत्। तत्र कायवाग्बुद्धिविषया ये मलापर्यवस्थिताः चिकित्सालक्षणाध्यात्मशास्त्रैस्तेषां शास्त्रैस्तेषां विशुद्धयः इति उक्तम्। तत्र तर्हि तत्र उक्तं यदा शरीरस्य दोषाः भवन्ति तर्हि तस्य कृते वैद्यशास्त्रं यदा तत्र उक्तम् आयुर्वेद इत्यादिकं तत्र तस्मिन् विषये उक्तं। तदनन्तरम् उक्तं बौद्धिकविषयेषु यदि दोषाः बुद्धिसम्बन्धिविषयाः भवन्ति तस्य कृते उक्तं तत्र अध्यात्मशास्त्रं रागद्वेषादीनां कृते। तदनन्तरं वाङ्मलानां विषये तत्र प्रतिपादितं तस्य दोषनिवारणाय वाङ्मलानां विशुद्धि नाम लक्षणशास्त्रम् इति उक्तम्। लक्षणशास्त्रं चिकित्सा लक्षण अध्यात्मशास्त्रम् इति लक्षणशास्त्रम् इत्युक्ते व्याकरणम् इत्यर्थः। तर्हि व्याकरणमपि तत्र व्याकरणम् एका स्मृतिः अस्ति। तर्हि तत्र एवं तेन द्वारा किं भवति तत्र तस्य दोषपरिहाराय व्याकरणमिति वाङ्मलानां दोषपरिहाराय तत्र व्याकरणशास्त्रस्य आवश्यकता अस्ति। व्याकरणशास्त्रं तदर्थं योग्यम् इति उक्तं। तत्र तावदेव ह्यस्तनविषये आसीत् चर्चाविषयः। तदनन्तरम् इदानीम् अपभ्रंशो नाम किम्? अपभ्रंशस्वरूपं किमस्ति? अपभ्रंशस्य किं स्वरूपम् इति तत्र अग्रे कः पुनः अपभ्रंशो नाम इत्यतः इति अग्रिमविषयः। अत्र एते अग्रिमश्लोकाः अत्यन्तसरलाः श्लोकाः केवलम् अपभ्रंशविषयं प्रतिपादयन्ति। अपभ्रंशाः के इति तस्य स्वरूपं किं तादृशविषये प्रतिपादयति। तत्र प्रथममस्ति तत्र कः पुनः अपभ्रंशः नाम? अपभ्रंश इत्युक्ते कः, कस्य अपभ्रंशो इति नाम इति तस्मिन् विषये प्रतिपादयति अग्रिमा कारिका। तत्र एवमस्ति, कारिकां वयं पठामः, तदनन्तरम् अहं तस्य विवरणं करिष्यामि। कारिका अस्ति शब्दसंस्कारहीनो यो गौरिति प्रयुयुक्षिते तमपभ्रंशमिच्छन्ति विशिष्टार्थनिवेशिनम्। पुनः एकवारं शब्दसंस्कारहीनो यो गौरिति प्रयुयुक्षिते तमपभ्रंशमिच्छन्ति विशिष्टार्थनिवेशिनम्। तत्र एवमस्ति, शब्दः संस्कारहीनः यः गौरिति प्रयुयुक्षिते तम् अपभ्रंशम् इच्छन्ति
विशिष्टार्थनिवेशिनम् इति अस्ति पदच्छेदः। शब्दः संस्कारहीनः यः गौरिति प्रयुयुक्षिते तम् अपभ्रंशम् इच्छन्ति विशिष्टार्थनिवेशिनम् इति अस्ति। यदा एकेन केनापि गौः इति वक्तव्यम् अस्ति, प्रयोक्तुम् इच्छति इति प्रयुयुक्षति इति अर्थः। प्रयुयुक्षति इत्युक्ते प्रयोक्तुम् इच्छति। केनापि प्रयुयुक्षिते प्रयोक्तुम् इष्टे प्रयोक्तुम् इच्छति यः कोऽपि किं प्रयोक्तुम् इच्छति? गौः इति वक्तुम् इच्छति। गौः इति प्रयोक्तुम् इच्छति, तथा वक्तव्यम् इति तस्य इच्छा। सः प्रयुयुक्षु अस्ति, प्रयोक्तुम् इच्छा अस्ति तस्य, प्रयोक्तुम् इच्छुः प्रयुयुक्षु अस्ति। तर्हि परन्तु सः संस्कारहीनः अस्ति, तस्य कदाचित् तत् शब्दस्य उच्चारणं कर्तुं न शक्नोति। तर्हि सः किं करोति? तस्य तावन् संस्कारः नास्ति इति कृत्वा सः किं करोति? संस्कारहीनः शब्दः प्रयुज्यते। अर्थात् तत्र वयं जानीमः, पस्पशान्निके तत्र वयं चर्चां कृतवन्तः, यदा एकस्य साधुशब्दस्य बहवः अपभ्रंशाः सन्ति इति। बहवः अपभ्रंशाः सन्ति। एकः साधुशब्दः, तस्य बहवो अपभ्रंशाः इति अस्ति। यदा गौ इत्यस्य गावी, गोणी, गोपातलिका इत्यादि भिन्न भिन्न अपभ्रंशाः अपि सन्ति। अर्थात् एकस्य शब्दस्य एक एव अपभ्रंशः इत्यपि नास्ति। एकः साधुशब्दः, तस्य बहवः अपभ्रंशाः अपि भवितुमर्हन्ति। तर्हि गौः इति प्रयुयुक्षा, प्रयोक्तुमिच्छा, तादृशे इष्टे सति यः संस्कारहीनः शब्दः इत्युक्ते गाव्यादयः, गावी गाव्यादिः निष्पद्यते, प्रयुज्यते। गावी, गोणी इत्यादिषु कोऽपि वा एकस्य शब्दस्य उच्चारणं करोति, निष्पद्यते। तर्हि तत्र किमस्ति? तं विशिष्टार्थनिवेशिनं शब्दस्वरूपम्। तत्र वस्तुतः किमस्ति? तत्र गौः इत्यर्थे यदा सास्ना काङ्कूल ककुत गुरविषाणि यस्य अस्ति, तर्हि तस्मिन् अर्थे यदि गौ इति तस्य वाचकं, तस्मिन् अर्थे यदि यः कोऽपि वा भवतु गौः इति वदति वक्तव्यं, तर्हि तस्मिन् अर्थे अपरः कश्चन गावी, गोणी इत्यादि शब्दानां प्रयोगं करोति चेत् सः शब्दः अपभ्रंशः इत्युच्यते। तद् अपभ्रंशस्य वैशिष्ट्यम्। अर्थात् यस्मिन् अर्थे, कारण गोणी इति प्रयुक्तः, गौः इत्यर्थे गोणी इति शब्दः साधु अस्ति। सर्वत्र गौः गोणी इति शब्दः साधु नास्ति, गौः इत्यर्थे असाधु भवति। तेन कारणेन आचार्यः विवरणे तृतीया पंक्ति तं विशिष्टार्थनिवेशिनम्, अर्थात् तं विशिष्टार्थनिवेशिनम्, अर्थात् गौः इत्यर्थे संस्कारहीनः शब्दः निष्पद्यते, प्रयुज्यते। प्रयुज्यते इति अस्माभिः योजनीयं, तत्र प्रयुज्यते। तं विशिष्टार्थनिवेशिनम्, तस्मिन् अर्थे, विशिष्टार्थे, गौः इत्यस्य विशिष्टार्थे इत्युक्ते सास्नकाकुल ककुत गुरविषाणयुक्त इति यदस्ति, यः गौः शब्दः अस्ति, तस्मिन् अर्थे तं विशिष्टार्थनिवेशिनम्, अर्थात् विशिष्टे अर्थे एषः शब्दः प्रयुक्तः। कः शब्दः? गोणी वा गावी वा इति शब्दः कस्मिन् अर्थे प्रयुक्तः? गौः इति विशिष्टार्थे प्रयुक्तः। तर्हि यदि तस्मिन् अर्थे प्रयुज्यते तर्हि तत् शब्दस्वरूपं किमस्ति? अपभ्रंशम् इति वक्तुम् इच्छन्ति।
तर्हि सः शब्दः अपभ्रंशः, तस्य नाम अपभ्रंशः इति। तर्हि तस्मिन् अर्थे यः शब्दः गौः इत्यर्थे प्रयुज्यमानः गावी, गोणी, गोपातलिका इत्यादि इत्यादि शब्दाः किं भवन्ति? असाधु शब्दाः भवन्ति। तेषां तत्र किं भवति? अपभ्रंशाः इति प्रयोगः। शब्दप्रकृति अपभ्रंशः इति तत्र संग्रहकारस्य वाक्यं। तत्र पश्यतु, गौः इति प्रयुयुक्षिते, गौः इति वक्तुमिच्छति, गौः इति प्रयुयुक्षिते गौरिति प्रयोक्तुमिष्टे सति यः संस्कारहीनः शब्दः गाव्यादि निष्पद्यते विशिष्टार्थनिवेदनं विशिष्टे शासनादिमत्वे इत्यर्थः। शासनादिमत्वे इत्यर्थे अर्थात् तद्वहम् उक्तवान् शासनाकाङ्कूलककुतपुरुषविषाणानां सम्प्रत्ययः भवति इति उक्तं। तर्हि तस्मिन् अर्थे यः गोणिगावि इत्यादि शब्दानां प्रयोगः क्रियते, प्रयोगः येन क्रियते, तत्र ताम् अपभ्रंशम् इच्छन्ति, तम् अपभ्रंशम् इच्छन्ति, तं शब्दस्वरूपम् अपभ्रंशम् इच्छन्ति। अपभ्रंशमिति कथयन्ति, अपभ्रंशम् इत्युच्यते इत्यर्थः। तम् अपभ्रंश, तर्हि स्पष्टमस्ति, अपभ्रंशो नाम साधुशब्दस्य स्थाने प्रयुज्यमानः असाधुशब्दः, अर्थात् संस्कारहीनः शब्दः अपभ्रंशः। अपभ्रंशो नाम संस्कारहीनः शब्दः। कथं, कीदृशं? गौः इति प्रयुज्यते तद् तस्य उपलक्षणं। गौः इति वक्तुम् इच्छति, यदा वक्तुमिष्टे सति संस्कारहीनः शब्दः मुखात् निर्गतः, तं विशिष्टार्थनिवेशिनं शब्दस्वरूपं किं प्रतिपादयति, किं कथयति? अपभ्रंशमिति इच्छन्ति इत्यर्थः। तत्र तावदेव वक्तव्यमस्ति। तत्र पश्यतु, एकवारं पुनः अन्वयं वदामि। गौः इति प्रयुयुक्षिते यः संस्कारहीनः शब्दः प्रयुज्यते, प्रयुज्यते इति तत्र नास्ति, प्रयुज्यते इति अस्माभिः योजनीयं। प्रयुज्यते तं विशिष्टार्थनिवेशिनं, तत्र यः विशिष्टार्थः अस्ति तस्मिन् निवेशिनं शब्दस्वरूपं किं भवति? अपभ्रंशम् इति वक्तुम् इच्छन्ति, इति वक्तुम् इति तत्र योजनीयमस्ति। अपभ्रंशम् इति तत्र वक्तुम् इच्छन्ति, अर्थात् यत् अपभ्रंश इति नाम्ना कथयितुम् इच्छन्ति इत्यर्थः। तावदेव अस्ति अपभ्रंशस्य स्वरूपं। तर्हि अपभ्रंश नाम साधुशब्दस्य स्थाने प्रयुज्यमानः संस्कारहीनः शब्दः अपभ्रंशः इत्यर्थः। इति स्पष्टमस्ति। तत्र साधुशब्दस्य स्थाने प्रयुज्यमानः संस्कारहीनः शब्दः अपभ्रंशः इति सामान्यरूपेण तस्य विवरणं तावदेव अस्ति। पठामः। शब्दसंस्कारहीनो यो गौरिति प्रयुयुक्षिते तमपभ्रंशमिच्छन्ति विशिष्टार्थनिवेशिनं व्यवस्था असाधुत्व व्यवस्था, एषा व्यवस्था अर्थाश्रिता भवति। अर्थाधारेण साधुत्व व्यवस्था अनन्तरम् असाधुत्व व्यवस्था च भवति। शब्दानां साधुत्वम् अर्थविशेष निबन्धनम् इत्युच्यते। अर्थविशेषे आधारितमस्ति। कारण कः शब्दः प्रयुज्यते इति कृत्वा सः शब्दः साधु वा असाधु वा इति वक्तुं न शक्यते। कस्मिन् अर्थे अयं शब्दः प्रयुक्तः इति यदा ज्ञायते तदा वक्तुं शक्यते कः एषः शब्दः साधु वा असाधु वा इति। उदाहरणाय श्लोकात् पूर्वमेव किञ्चित् उदाहरणं वदामि।
अश्वः इति अस्ति। यदि कोऽपि अश्वः इत्यस्य स्थाने अश्वः इति उक्तवान्, सकारस्य उच्चारणं कृत्वा अश्वः इति वक्तुम् इच्छति, परन्तु यदा कथितं तदा संस्कारहीनः अश्वः इति पदं तत्र पश्यतु, केवलम् अश्वशब्दः, अश्व इति शब्दः साधुशब्दः वा असाधुशब्दः वा इति प्रश्नः। तत्र तथा वक्तुं न शक्यते। अश्वशब्दः केवलम् अर्थेन विना अयं साधुशब्दः वा असाधुशब्दः वा इति वक्तुं न शक्यते। यदि अश्वः घोड़ा तस्मिन् अर्थे यदि कोऽपि अश्व इति वदति चेत् सः असाधु प्रयोगः। परन्तु यस्य हस्ते स्वं नास्ति, अर्थात् दरिद्रः, स्वम् इति किमपि सम्पत्तिः नास्ति, धनं नास्ति, तादृशः अस्ति अश्वः, अर्थात् तस्य स्वं किमपि नास्ति। तस्मिन् अर्थे यदि कोऽपि अश्वः इति शब्दस्य प्रयोगं करोति, अश्वः इति शब्दस्य प्रयोगं करोति चेत् सः शब्दः साधु अस्ति। तर्हि शब्दः एकः अश्वः इति, परन्तु एकस्मिन् अर्थे असाधु शब्दः, अपरस्मिन् अर्थे सः साधु शब्दः। अश्वः इत्यर्थे अश्वपदम् असाधु, परन्तु निर्धनः इत्यर्थे यस्य हस्ते किमपि नास्ति, जीवने तस्य हस्ते किमपि नास्ति इत्यर्थे किं भवति, यदा धनाभावं सूचयितुम् अश्वः इति शब्दः साधु। तर्हि शब्दः एकः, सः एकस्मिन् अर्थे साधु भवति, अपरस्मिन् अर्थे असाधु भवति इति नियमः। एवमेव गोणी, गौः इत्यर्थे गोणी इति शब्दः बभ्रंशः असाधु, परन्तु गोणी इति वयं वदामः। गोणी इत्युक्ते कस्मिन् अर्थे गोणी इति शब्दः प्रयुज्यते? गोणी इति वयं वदामः, गोणी इत्युक्ते किं, यदा बोरी इति वदामः तदा बृहत् थैली, यदा बोरी इति हिंदी भाषायाम् उच्यते बोरी, तद् गोणी। तर्हि अन्यथा गोणी इत्यस्य किं वदामः, बकेट् इत्यर्थेपि गोणी इति प्रयोगः अस्ति। तस्मिन् अर्थे गोणी शब्दः साधु अस्ति। यदा गोणी एक गोणी परिमितं धान्यम् इत्यर्थे गोणी शब्दः साधु। गौः इत्यर्थे गोणी शब्दः असाधु। तर्हि गोणी शब्दः साधु वा असाधु वा इति अर्थाश्रितः अस्ति, अर्थस्य उपरि आश्रितः अस्ति। एषः शब्दः साधुशब्दः वा, एषः शब्दः असाधुशब्दः वा इति। तदेव अहम् उक्तवान्, यदा धनाभावं दर्शयति अश्वः इति तत् साधु, परन्तु अश्वः इत्यर्थे अश्वः इति शब्दः एवमेव गौ इत्यर्थे गोणी इति असाधु, परन्तु यदा द्रोणी तत्र गोणी इति बोरी, तस्मिन् अर्थे सः शब्दः बाल्टी इत्यादि पात्रविशेषे अर्थे सः शब्दः साधु भवति। तस्मादेव किम् अस्माभिः उक्तं, तत्र शब्दानां साधुत्व असाधुत्व व्यवस्था अर्थाधारिता अस्ति, अर्थस्य आधारेण भवति इत्यर्थः। एकनिमेषम्। अर्थेन विना तत्र न भवति, अर्थाश्रिता अस्ति इत्याशयः। तर्हि तत्र पुनः अग्रे पश्यामः। इदानीम् एतां कारिकां पश्यामः वयं, कारिकायाः विवरणं पश्यामः तत्र कथमस्ति इति। अश्वगोण्यादयः शब्दाः
तत्र अस्वगुण्यादयः शब्दाः किं भवति? शब्दाः साधवः विषयान्तरे निमित्तभेदाद् सर्वत्र साधुत्वं च व्यवस्थितम् इति अस्ति। सर्वत्र साधुत्वं च व्यवस्थितम् अस्ति। तर्हि पश्यतु, शब्दः संस्कारहीनः अपभ्रंशः, परन्तु संस्कारहीनः इति कस्मिन् अर्थाधारेण संस्कारहीनः इति भवति। एकः शब्दः कस्मिंश्चित् अर्थे असाधु भवति, कस्मिंश्चित् अर्थे साधु भवति। तर्हि अत्र अस्ति अस्वगुण्यादयः शब्दाः साधवः विषयान्तरे निमित्तभेदात् सर्वत्र साधुत्वं च व्यवस्थितम् इति अस्ति। किमर्थं? यदा वयं वदामः अश्व इति शब्दः, अश्व इत्यस्य स्थाने गौः इत्यस्य स्थाने गोणी इति शब्दः इति अस्वगुण्यादयः शब्दाः विषयान्तरे साधवः, अपरस्मिन् अर्थे ते साधवः भवन्ति, ते असाधु शब्दाः न। परन्तु अश्व इत्यर्थे अश्व शब्दः, गौ इत्यत्र गोणी शब्दः असाधु, परन्तु ते शब्द विषयान्तरे साधवः। इत्युक्ते यस्य धनाभावः अस्ति, यस्य हस्ते धनमेव नास्ति, सः इत्यर्थे अस्वः न स्वः, अस्वः, तस्मिन् अर्थे विषयान्तरे सः साधु शब्दः। गोणी, गोणी शब्दः अपि साधु। कस्मिन् अर्थे साधु? गोणी शब्दः बोरी इत्यर्थे साधु, परन्तु गौ इत्यर्थे असाधु, गौ इत्यर्थे असाधु भवति इति अस्माभिः ज्ञातव्यम्। तर्हि अस्वगुण्यादयः शब्दाः विषयान्तरे यदा नास्ति स्वं धनं, नास्ति स्वं धनम् इति अर्थे, नास्ति स्वं धनं यस्य, अस्मिन् अर्थे किं भवति? तत्र एकः, अनन्तरं द्वितीयः तु कस्मिन् अर्थे? तत्र अपरः अर्थः अस्ति, किमस्ति? आवपने अर्थे इति उक्तम्। आवपने अर्थे इत्युक्ते बोरी इत्यर्थे, आवपने अर्थे च साधवः। अश्वशब्दः नास्ति स्वं धनं यस्य इत्यर्थे शुद्धः साधु, आवपनार्थे गोणी शब्दः साधु इति साधवः विषयान्तरे निमित्तभेदाद् इत्युक्ते तत्र किमस्ति? प्रवृत्तिनिमित्तभेदाद्, प्रवृत्तिनिमित्तभेदाद् साधु असाधुत्वं भवति। यदा तत्र प्रवृत्तिनिमित्तभेदः अस्ति, अश्व इत्यस्य प्रवृत्ति भिन्ना अस्ति, अनन्तरम् अश्व इत्यत्र भिन्नमस्ति, तर्हि प्रवृत्तिनिमित्तभेदाद् सर्वत्र अस्वादिशब्दे साधुत्वं व्यवस्थितम् इति। तत्र सर्वत्र निमित्तभेदात् यः उद्देशः, अर्थात् कम् उद्दिश्य कस्य शब्दस्य प्रयोगः, कं पदार्थम् उद्दिश्य कस्य शब्दस्य प्रयोगः, तदाधारेण तदेव निमित्तभेदात्, निमित्तस्य भेदानुसारं तत्र किं भवति? साधुत्वं, प्रयोगसाधुत्वं व्यवस्थितं वर्तते, निश्चितं वर्तते इत्यर्थः। तर्हि आशयः एषः, कोऽपि शब्दः केवलं श्रुत्वा अयं शब्दः साधुशब्दः असाधुशब्दः इति वक्तुं वयं न शक्नुमः। उद्देशं दृष्ट्वा वक्तव्यं। यदि कोऽपि गौ इत्यर्थे गोणी इति वक्तवान् तर्हि असाधु, आवपनार्थे गोणी इति उच्यते साधु, कोऽपि अश्वः इत्यर्थे अश्व इति वदति चेत् असाधु, नास्ति स्वं धनं यस्य इत्यर्थे अश्वः इति वदति साधु। तर्हि साधु असाधुत्वं केवलं शब्दाश्रितं न, तद् अर्थाश्रितम् अस्ति इत्यर्थः। निमित्तमनुसृत्य प्रयोगनिमित्तम् अनुसृत्य, प्रयोगनिमित्तम् आदाय साधुः आपनत्वं प्रवृत्तिनिमित्तत्वम् आदाय, तत्र पश्यतु, तत्र एवमस्ति, प्रवृत्तिनिमित्तत्वं धनाभावं
धनाभावं प्रवृत्तिनिमित्तम् आदाय प्रयुज्यमानः अश्वशब्दः साधुः। रैट, पश्यतु एकवाक्यं। धनाभावं प्रवृत्तिनिमित्तम् आदाय प्रयुज्यमानः अश्वशब्दः साधु। अश्वत्थजातिं प्रवृत्तिनिमित्तम् आदाय असाधुः। स्पष्टमस्ति खलु? अश्वत्थजातिं प्रवृत्तिनिमित्तं उत्पन्नत्वं प्रवृत्तिनिमित्तम् आदाय गोणी शब्दः साधु। आपनत्वं प्रवृत्तिनिमित्तम् आदाय गोणी शब्दः साधु। गोत्वजाति प्रवृत्तिनिमित्तम् आदाय च असाधु। गोत्वजाति तत्र भवति चेत् गोणी इति असाधु इति। अन्यादयः शब्दाः विषयान्तरे साधवः भवन्ति इति अध्याहार्यम् अस्माभिः। अश्वगोण्यादयः शब्दाः विषयान्तरे साधवः भवन्ति। निमित्तभेदात् साधुत्वं व्यवस्थितं वर्तते। निमित्तभेदानुसारम् एतस्य निमित्तं वर्तते। पठामः। अश्वगोण्यादयः शब्दा साधवो विषयान्तरे निमित्तभेदात् सर्वत्र साधुत्वं च व्यवस्थितम्। पुनरेकवारम्। अश्वगोण्यादयः शब्दा साधवो विषयान्तरे निमित्तभेदात् सर्वत्र साधुत्वं च व्यवस्थितम्। अग्रे गच्छामः। तत्र अग्रिमः श्लोकः एषः विषयः एव। इदानीं विषयपरिवर्तनं नास्ति, समाप्तिपर्यन्तम् एषः विषयः एव अग्रे गच्छति। पूर्ण अपभ्रंशविचारः एव अस्ति अत्र। 50-100 श्लोकः। तत्र एवमस्ति। ते साधुष्वनुमानेन तदा प्रत्ययोत्पत्ति हेतवः तादात्म्यमुपगम्येव शब्दार्थस्य प्रकाशकाः। एकवारं। ते साधुष्वनुमानेन प्रत्ययोत्पत्ति हेतवः तादात्म्यमुपगम्येव शब्दार्थस्य प्रकाशकाः। ते साधुषु अनुमानेन प्रत्ययोत्पत्ति हेतवः तादात्म्यम् उपगम्य एव शब्दार्थस्य प्रकाशकाः इति। ते साधुषु अनुमानेन प्रत्ययोत्पत्ति हेतवः तादात्म्यम्
उपगम्य एव शब्दार्थस्य प्रकाशकाः इति अस्ति। सरलकारिका ते ते इति ते शब्दाः। के शब्दाः? अस्वं, गोणी इत्यादयः शब्दाः। ते शब्दाः इत्युक्ते अस्वगोण्यादयः शब्दाः। अस्वगोण्यादयः शब्दाः ते शब्दाः इति अस्वं, गोणी इत्यादयः शब्दाः। तत्र कथमस्ति? साधुषु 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 इत्युक्ते अर्थेषु प्रयुक्ताः। साधुषु अर्थेषु प्रयुक्ताः अर्थात् अश्वः, गौः इत्यादि साधुषु अर्थेषु ये प्रयुक्ताः अश्व, गोणी इत्यादयः शब्दाः ते शब्दाः साधुषु अर्थेषु प्रयुक्ताः। साधुषु अर्थेषु इत्युक्ते अर्थेषु प्रयुक्ताः इति अस्माभिः तत्र योजनीयम्। ते साधुषु इत्येव अस्ति तत्र कारिकायां। तत्र अस्माभिः ते इत्युक्ते के? ते शब्दाः। कीदृशाः शब्दाः? ते अभभ्रंशाः गाव्यादयः शब्दाः। अर्थात् पूर्वं ते अभभ्रंशाः कस्मिन् अर्थे? गाव्यादयः साधूनां शब्दानां विषये प्रयुज्यमाना। साधुषु प्रयुज्यमाना, साधु शब्दानाम् अर्थेषु प्रयुज्यमाना किं भवन्ति? अनुमानेन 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 इत्युक्ते साधु विषयकस्मरणेन। साधु विषयकस्मरणेन वयं किं कर्तुं शक्नुमः? प्रत्ययोत्पत्ति हेतवः भवन्ति। तेभ्यः शब्देभ्यः अपि अर्थबोधः तु भवति। तस्य कारणं किमस्ति? साधु शब्दानां स्मरणेन। भवन्तः अश्व इति साधु शब्दं जानन्ति, भवन्तः गौः इति साधु शब्दं जानन्ति। तेषां साधु शब्दानां स्मरणेन किं भवति? अश्व शब्दात् अश्व इत्यर्थबोधः भवति, गोणी शब्दात् गौः इत्यर्थबोधः भवति। तद् वस्तुतः साक्षात् अर्थबोधः न भवति। इत्युक्ते अर्थावबोधकत्वं केषामपि अस्ति? अभभ्रंशानामपि असाधुशब्दानामपि अर्थावबोधकत्वम् अस्ति। परन्तु तद् अर्थावबोधकत्वं कथं भवति इति प्रश्नः। कथं भवति इत्युक्ते अश्वशब्दात् अश्व इत्यर्थः न भवति, गोणी इति शब्दात् गौः इत्यर्थबोधः अपि न भवति। भवतां मनसि अश्व इति शब्दः अस्ति पूर्वमेव, गोः इति अर्थः पूर्वमेव अस्ति इति साधु शब्दान् भवन्तः जानन्ति। भवन्तः साधु शब्दान् जानन्ति। साधु शब्दान् जानन्ति इति कृत्वा तत्सम्बन्धी असाधु शब्दानां प्रयोगे सति तेषां साधु शब्दानां स्मरणेन प्रत्ययोत्पत्तिः भवति इत्यर्थः। प्रत्ययोत्पत्तिः नाम अर्थावबोधः भवति इत्यर्थः। प्रत्ययोत्पत्तिः अर्थावबोधकारणानि भवन्ति, प्रत्ययोत्पत्ति हेतवः भवन्ति। भवन्ति इति अस्माभिः योजनीयम्। भवन्ति इति क्रियापदं नास्ति, तत्र क्रियात्पदम् अस्माभिः योजनीयम्। तत्र साधुषु अर्थेषु अनुमानेन इति उक्तम्। अनुमानेन अनुमानेन इति उक्तं तत्र। तर्हि तत्र एवमस्ति, यदा अश्व इति शब्दात् अश्वशब्द इति अर्थबोधः न भवति। अर्थबोधः भवति, तत् कथं भवति?
भवन्तः अश्वशब्दं जानन्ति, साधुशब्दं जानन्ति। साधुशब्दज्ञानात् अनुमानेन अश्वशब्दात् अश्वार्थः प्राप्यते। एवमेव गोणी इति शब्दात् गौः इति अर्थबोधः साक्षात् न भवति, अनुमानेन भवति। कारण भवन्तः गौः इति शब्दं जानन्ति, गौः इति शब्दं जानन्ति इति कृत्वा किं भवति, तस्मात् अनुमानेन किं भवति, अनुमानेन साधुशब्दः भवति, तत्र साधुशब्दस्य स्मरणं भवति इति। तत्र किं भवति, तत्र एवमस्ति, ते साधुषु अनुमानेन अर्थेषु प्रयुक्ताः किं भवन्ति, अनुमानेन प्रत्योत्पत्तिहेतवः भवन्ति इति, अनुमानेन प्रत्योत्पत्तिहेतवः भवन्ति इति। तदनन्तरं किम् अस्ति, तादात्म्यम् उपगम्येव शब्द अर्थस्य प्रकाशकाः। तत्र एवमस्ति, तत्र प्रत्ययो अर्थावबोधकारणानि भवन्ति। पश्चात् तादात्म्यम् उपगम्येव, तत्र प्रक्रिया का भवति, तादात्म्यम् उपगम्यैव, अर्थतादात्म्यम् उपगम्य, अर्थस्य किञ्चित् तादात्म्यम् उपगम्य इव किं भवति, शब्दार्थस्य प्रकाशकाः भवन्ति। तत्र शब्दार्थस्य सः शब्दः तस्य अर्थस्य प्रकाशकाः भवन्ति। यदा कथम् इति प्रक्रिया तत्र वदति। तत्र गौः इति प्रयोक्तव्ये कस्यचित् केनचित् वक्तव्यं, गौः इति वक्तव्यं। गौः इति प्रयोक्तव्ये केनचित् अशक्त्या वा प्रमादेन वा गावी इति प्रयुक्तम् एवं वदति। कस्यचित् मुखतः किं भवति, प्रमादवशात् अथवा अशक्तिकारणेन किम् उक्तं, गावी इति प्रयुक्तम्। ततः श्रोतुः गौः इति प्रयोक्तव्ये गावी इति अनेन प्रयुक्तम् इति गोपतस्मृत्य किं वदति, अहम् एवं चिन्तयामि, अरे एषः गौ इति वक्तुम् इच्छति, परन्तु किं जातं, तस्य मुखतः गावी इति आगतं। तर्हि अनेन यत् प्रयुक्तं गोपदं स्मृत्य किं भवति, गोविषयकः बोधो जातः। तस्मात् गोविषयकः बोधः भवति, गोविषयः बोधः भवति। यदा वयं जानीमः, एतत् निरन्तरं वयं जानीमः, अस्माकं गृहे वा परिसरे वा ये कोऽपि वा भवति, कोऽपि वा शब्दः प्रयोक्तव्यः, तस्मिन् स्थाने सः अपरस्य शब्दस्य प्रयोगं करोति चेदपि वयं जानीमः, अरे अरे एषः एतत् वक्तुम् इच्छति इति वयम् अवगन्तुं शक्नुमः। तस्य कारणं किमस्ति, साधुशब्दस्मरणेन वयं कर्तुं शक्नुमः। तर्हि अर्थतादात्म्यम् उपगम्य तत्र किं प्रवृत्तं भवति, तर्हि अर्थबोधः जातः भवति। तत्र गोविषयबोधः, ततः पार्श्वस्थेन गावी शब्दादेव अस्य बोधः जातः इति भ्रान्त्या प्रतिपन्नमिति तेन गावी शब्दस्य गोरूपे अर्थे तादात्म्याभावेपि तादात्म्यम् उपगम्य गावी शब्दादेव तत्र साक्षात् बोधः भवति इति भावः। तत्र किमस्ति, इदानीम् एकः अपरं प्रति गावी इति उक्तं, यः श्रुतवान् सः ज्ञातवान्, तस्य गोशब्दस्य स्मरणमस्ति पूर्वमेव स्मरणमस्ति इति कृत्वा सः गावी इति श्रुत्वा सः ज्ञातवान् एषः किं वदति, गौः इति वक्तुमिच्छति इति। तद् एतत् सर्वं श्रुत्वा तृतीयः कश्चन तिष्ठति। तर्हि देवदत्तः यज्ञदत्तम् उद्दिश्य उक्तवान् गावी इति। यज्ञदत्तः तत् ज्ञातवान् एषः किं वक्तुमिच्छति इति। तर्हि ए बि अभवत्। इदानीं सि एतद्द्वयोः सम्भाषणं शृणोति। देवदत्त यज्ञदत्तयोः सम्भाषणं गङ्गादत्तः शृणोति। तर्हि गङ्गादत्तः किं चिन्तयति, गावी इति शब्दादेव अस्य बोधः जातः इति। सः न जानाति खलु, एषः देवदत्तः यज्ञदत्तं प्रति गावी इति उक्तवान्। तर्हि यज्ञदत्तः अर्थम् अवगतवान्। तत् केन कारणेन अर्थम् अवगतवान्, सः साधुशब्दं स्मरति इति कृत्वा। परन्तु तृतीयः तन्न जानाति। तृतीयः किं चिन्तयति, पश्यतु पश्यतु गावी इति वदति, तस्य अर्थबोधः जातः इति भ्रान्त्या प्रतिपन्नमिति तेन गावी शब्दस्य गोरूपे अर्थे तादात्म्याभावेपि तादात्म्यम् उपगम्य
गावी शब्दादपि साक्षात् बोधः भवति इति भावः। तत्र किमस्ति, तादात्म्य अभावे तादात्म्यं भवति तदेव भवति, परन्तु तृतीयः यः शृणोति सः न जानाति, सः प्रक्रिया का जाता इति सः न जानाति। सः वदति किं, गावी शब्दस्य गोरूपे अर्थे तादात्म्य अभावेपि तादात्म्यम् उपगम्य गावी शब्दादेव साक्षात् बोधः भवति इति। गावी शब्दादेव साक्षात् गो शब्दस्य बोधः भवति इति तृतीयः चिन्तयति। तृतीयः तथा चिन्तयति किं, यदा यशस्य गावी इत्यस्मादेव साक्षात् बोधः जातः इति, परन्तु सा तु भ्रान्तिः अस्ति। तदा बोधः न जायते। बोधः तु साधु शब्दस्मरणेनैव भवति। यस्य साधु शब्दस्य स्मरणं नास्ति, यदा गौः इति साधु शब्दस्य स्मरणं यस्य नास्ति, सः गावी इत्यस्य अर्थम् अवगन्तुं न शक्नोति। तत्र संशयलेशोऽपि न। तत्र तादात्म्यम् उपगम्य एव शब्दार्थयोः तादात्म्यम् अवगम्य एव, तत्र तादात्म्य धातु अवगमनं विना न भवत्येव। कारण सः गौः इति जानाति, गावी इति श्रुत्वा तत्र तयोः द्वयोः मध्ये तादात्म्यम् उपगम्य शब्दार्थस्य प्रकाशकाः भवन्ति, ते अपभ्रंशाः। तदा ते अपप्रकाशकाः भवन्ति, तथा ते प्रकाशकाः भवन्ति। अन्यथा स्वयं प्रकाशकाः न, स्वयं तेषां प्रकाशकत्वं न, केषाम् अपभ्रंशानां स्वयं अर्थप्रकाशत्वं नास्ति। ते कथं भवन्ति, तादात्म्यम् उपगम्य इव, अर्थात् एवमेव एतस्मिन् अर्थे एषः शब्दः इति तथा ते अवगन्तुं शक्नुवन्ति। अर्थात् साक्षात् तत्र न भवति। साक्षात् शब्दात् यदि भवति चेदपि तद् तादात्म्येनैव भवति। तर्हि सः किं भवति, तृतीयस्य कृते साक्षात् भवति। तृतीयस्य कृते साक्षात् भवति कथं, तृतीयस्य कृते साक्षात् भवति, यशः गावी इति उक्तवान्, सः गावी इति गौ इति अवगतवान्। तर्हि तृतीयस्य गावी इत्युक्ते गौ इति तस्य तु साक्षात् बोधः अपि भवति। 1 2 3 भवति खलु, 1 2 3 एषः एकः गोडी गावी इति शब्दः प्रयुक्तवान्। तर्हि गावीम् आनयतु इति उक्तवान्। ए कं प्रति, कमुद्दिश्य, बी तमुद्दिश्य वदति गावीम् आनयतु। तर्हि बी सः गौः इति शब्दं जानाति, तेन कारणेन तस्य गावी इति शब्दस्य अनुमानेन, गोशब्दानुमानेन सः गावी इति गौः इति ज्ञातवान्। तद् आधारेण सः गावम् आनीय तस्मै दत्तवान्। एतत् सर्वं तृतीयः कश्चन पश्यति। तर्हि तृतीयस्य कीदृशं ज्ञानं भवति, तृतीयस्य तु सः किं पश्यति, गावी इति शृणोति, गोपदार्थम् आनयति। तर्हि सः किं चिन्तयति, गावी इत्युक्ते गौ इति तस्य साक्षात् अर्थबोधः भवति। बी इत्यस्य कथम् अर्थबोधः जातः, साधु शब्दस्मरणेन। परन्तु तृतीयस्य कृते साधु शब्दबोधनस्य आवश्यकता नास्ति। किमर्थं नास्ति, सः प्रत्यक्षं दृष्टवान्, तत्र गौ इत्युक्ते गावी इत्युक्ते गौ इति। तर्हि तस्य तु किं भवति, साक्षादेव तस्य बोधः इत्यर्थः, तस्य साक्षात् बोधः भवति तृतीयस्य। तत्र तादात्म्यम् उपगम्येव शब्दार्थस्य प्रकाशकाः इति तत्र तावदेव। तत्र केवलं गावी इत्यादि शब्देभ्यः अपभ्रंशेभ्यः अर्थबोधः भवति इति केवलं भासते, तथा वस्तुतः नास्ति। तत्र भासते एवमेव, तावदेव, अन्यथा सत्यं तथा नास्ति। सत्यं कदापि अपभ्रंश शब्देभ्यः अर्थबोधकत्वं न भवति, तस्य भिन्ना प्रक्रिया अस्ति इति आचार्यः अनया कारिकया प्रतिपादितम्। अस्तु,
तर्हि अग्रे गच्छामः। अहं पाठयन्नस्मि। तर्हि अग्रे तत्र एवमस्ति। इदानीं वेदस्य वयम् एकवारं पश्यामः। तत्र कथमस्ति, ते शब्दाः साधुषु अर्थेषु प्रयुक्ताः अनुमानेन प्रत्ययोत्पत्तिहेतवः भवन्ति। तादात्म्यम् उपगम्यैव शब्दार्थस्य प्रकाशकाः भवन्ति। शब्दार्थस्य प्रकाशकाः भवन्ति इति अन्वयः भवति। तावदेव तत्र वक्तव्यमस्ति। इदानीम् एकवारं पठामः। ते साधुष्वनुमानेन प्रत्ययोत्पत्तिहेतवः तादात्म्यमुपगम्येव शब्दार्थस्य प्रकाशकाः अपभ्रंशानां साक्षात् वाचकत्वं नास्ति। अपभ्रंशानां साक्षात् वाचकत्वं नास्ति इति तत्र अग्रिमा कारिका। अपभ्रंशानां तत्र साक्षात् परम्परया भवति। यदा साधुशब्दस्य स्मरणेन तद् भवितुमर्हति, तर्हि तत्र तस्मिन् विषये इदानीम् अग्रिमा कारिका पठाम्यहम्। न शिष्टैरनुगम्यन्ते पर्याया इव साधवः ते यतस्मृतिशास्त्रेण तस्मात् साक्षादवाचकाः। पुनरपि एकवारं। न शिष्टैरनुगम्यन्ते पर्याया इव साधवः ते यतस्मृतिशास्त्रेण तस्मात् साक्षादवाचकाः। एवं न शिष्टैः अनुगम्यन्ते पर्यायाः इव साधवः ते यतः स्मृतिशास्त्रेण तस्मात् साक्षात् अवाचकाः इति। न शिष्टैः अनुगम्यन्ते पर्यायाः इव साधवः ते यतः स्मृतिशास्त्रेण साक्षात् अवाचकाः इति। यतः शिष्टैः ते साधवः इव स्मृतिशास्त्रेण न अनुगम्यन्ते तस्मात् ते साक्षात् अवाचकाः। किमर्थम् अपभ्रंशानां साक्षात् वाचकत्वं नास्ति? यतः केनचित् केनापि यतः तत्र किमस्ति? शिष्टैः। शिष्टैः इत्युक्ते शिष्टैः आचार्यैः विद्वद्भिः ये विद्वांसः सन्ति ते पर्यायाः इव ते पर्यायाः। शिष्टैः पर्यायाः साधवः इव ते, अर्थात् पर्यायाः साधवः इव ते इत्युक्ते अपभ्रंशाः अश्व गोणी इत्यादि ते साधुपर्यायाः इव, अर्थात् साधुशब्दानां
पर्यायाः इव ते असाधवः न अनुगम्यन्ते। अर्थात ते साधु शब्दानां पर्याय इव इत्युक्ते अस्य शब्दस्य पर्यायः अस्वं, गौः इत्यस्य पर्यायः गौः इति गोणी इति पर्यायरूपेण शिष्टैः तत्र किं स्मृतिशास्त्रेण इत्युक्ते व्याकरण स्मृतिना न अनुगम्यन्ते इत्युक्ते तत्र न स्वीकुर्वन्ति इत्यर्थः। न अनुगम्यन्ते, शिष्टैः न अनुगम्यन्ते, शिष्टैः न स्वीकुर्वन्ति, शिष्टाः न स्वीकुर्वन्ति। किं न स्वीकुर्वन्ति? ते शब्दाः अथवा तान् शब्दान् इत्युक्ते कान् शब्दान्? अभभ्रंशान्, अस्वं, गोणी इत्यादीन् शब्दान् साधुपर्यायान् इव न स्वीकुर्वन्ति इत्यर्थः। स्मृतिशास्त्रेण न स्वीक्रियते, तदेव कर्मणि प्रयुक्ते शिष्टैः न अनुगम्यन्ते, न स्वीक्रियन्ते। केन स्वीक्रिय किं न? ते साधवः इव, साधुपर्यायाः इव, पर्यायाः साधवः इव ते असाधवः स्मृतिशास्त्रेण व्याकरणस्मृतिसूत्रेण न अनुगम्यन्ते। तस्मात् किं भवति? एते ते, तस्मात् ते, ते इत्युक्ते ब्राकेट् मध्ये ते इति देयं, तस्मात् ते, ते इति ते अपभ्रंशाः साक्षात् अवाचकाः, तेषां साक्षात् अर्थबोधकत्वं नास्ति इत्यर्थः। तेषां साक्षात् अर्थबोधकत्वं नास्ति इति आशयः। अपभ्रंशेभ्यः अर्थबोधः भवति, तद् अनुमानेन भवति। यदा कश्चन ग्रामीणः गौ इत्यस्य स्थाने गावी इति उक्तं, तर्हि सः साधुशब्दं स्मरति, तदनन्तरं तत्र अनुमानमपि करोति, एषः एतदेव उक्तवान् स्यात् इति। तत्र वयं बहिः किं जानीमः? वयं बहिः तु एतदेव ज्ञातवन्तः, अरे एषः गावी इति उक्तवान्, सः अर्थबोधं गृहीतवान्। बाह्यं वयं जानीमः न, अन्तरङ्गे किं प्राचलति इति वयं किं जानीमः? अन्तरङ्गे किं चलति? अन्तरङ्गे चलति यत् सः अनुमानं करोति, अनुमानं कृत्वा तद् अनुमानेन सः गावी इत्युक्ते गौः इति अर्थं सः अन्तःकरणे तस्य तद्भवति। एतत् सर्वं शीघ्रम् अन्तः भवति, बौद्धिकव्यापारः भवति। एतेन बौद्धिकव्यापारेण सह गावी इति शब्दात् गौः इति अर्थम् अवगच्छति। बहिः वयं पश्यामः यत् सत्यं वयम् अवगतवन्तः, परन्तु तथा न भवति। तस्य अन्तः यद् बौद्धिकव्यापारं भवति, एकः पुनर्विचारः भवति। तस्मात् पुनर्विचारादेव वस्तुतः तस्य अर्थबोधः भवति, अन्यथा तु न भवति। तर्हि तृतीयस्य तु किमपि वक्तव्यमेव नास्ति। सः तृतीयः एतत् सर्वं किम् अवगच्छति? तृतीयः यः पश्यति सः तु किमपि अवगन्तुं न शक्नोति। तर्हि तत्र केवलम् अपभ्रंशात् अर्थबोधः भवति इति केवलम् एकः भ्रमः, कश्चन भ्रमः। सः अपभ्रंशात् अर्थबोधः भवति इति भ्रमः। वस्तुतः तथा अपभ्रंशात् अर्थबोधः न भवति। अपभ्रंशानां किं नास्ति? वाचकत्वं नास्ति। ते सर्वे अवाचकाः इत्यर्थः। ते अवाचकाः भवन्ति, तेषाम् अर्थबोधकत्वं नास्ति इति अस्ति। तर्हि एवं तस्य श्लोकस्य आशयः। न शिष्टैः, न यतः शिष्टैः ते पर्यायाः साधवः इव, ते साधवः पर्यायाः इव
स्मृतिशास्त्रेण न अनुगम्यते। तस्मात् ते अर्थात स्मृतिशास्त्रेण व्याकरणस्मृतिना न अनुमन्यन्ते। तेन कारणेन तस्मात् ते इति अपभ्रंशाः साक्षात् अवाचकाः भवन्ति इत्यर्थः। तावदेव वक्तव्यमस्ति तस्मिन् विषये। न शिष्टैरनुगम्यन्ते पर्याया इव साधवः ते यतः स्मृतिशास्त्रेण तस्मात् साक्षादवाचकाः। इदानीम् एकं श्लोकमपि वयं पश्यामः। अपभ्रंशेभ्यः साधुशब्दज्ञानं कथं भवति इति एकेन उदाहरणेन अत्र प्रदर्श्यते। अपभ्रंशात् साधुशब्दज्ञानं कथं भवति इति विषये एकेन उदाहरणेन तत्र प्रतिपादयति, दर्शयति। उदाहरणमस्ति, दृष्टान्तमस्ति। कश्चन बालकः अम्बा अम्बा इति वक्तुम् इच्छति आरम्भे, परन्तु यदा आरम्भकाले सः अम्बा अम्बा इति वक्तुं न शक्नोति, तर्हि बा बा इति सः उच्चारणं करोति। परन्तु या माता तत् शृणोति अथवा अन्ये प्रतिदिनं तस्य व्यवहारं शृणोति, सः अवगच्छति एषः बा बा इति वदति चेदपि सः अम्बा अम्बा इति वक्तुम् इच्छति अथवा सः अम्बा अम्बा इत्येव वदति। यदा तत्र शिशवः अस्पष्टम् उच्चारणं कुर्वन्ति, परन्तु मातरः अवगच्छन्ति एषः किं वदति। सः ते मातरः वदन्ति, यदि वयं पृच्छामः मातुः समीपे एषः बालकः शिशुः किं वदति, तर्हि माता स्पष्टं वदति एषः एवं वदति। कारणं किं? निरन्तरश्रवणेन तस्याः साधुशब्दस्य स्मरणेन च सा ततः अवगच्छति किम् एषः शिशुः अपभ्रंशः अस्ति, तथापि सा माता साधुशब्दं ततः अवगच्छति। दृष्टान्तमस्ति एतत्, दृष्टान्तमस्ति। बालकाः यदा भिन्नभिन्नशब्दान् यदा तत्र कोऽपि गौ बहिर्गच्छति, तर्हि बालकः अत्र अन्तः उपविश्य तत् पश्यति चेत् सा बा बा इति किमपि वदति, तर्हि अवगच्छति एषः तं गाम् उद्दिश्य एतद् वदति अथवा एतद् उद्दिश्य सः वदति इत्यादिकं सर्वं। यदा सामान्यतः बालकाः यदा एवमस्ति, यदा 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 मम पुत्र्याः बाल्यकाले अहं दृष्टवान्, तस्याः फ इति वर्णः मुखे न आयाति स्म। सा सर्वदा फैन् इत्यस्य चान् इति वदति स्म। तर्हि फैन् इति वदति, सा चान् चान् इति वदति चेत् वयं सर्वे अवगच्छामः सा किं वक्तुम् इच्छति। सा फैन् इति वक्तुम् इच्छति इति वयं जानीमः। तर्हि परन्तु सा अपभ्रंशः, सः शब्दः अपभ्रंशः, स अवाचकः, साधुशब्दः प्रयोगः, परन्तु साधुशब्दस्य स्मरणं भवति तेन। तर्हि फैन् इत्युच्चार्यते, चान् इति वदति, तर्हि चान् इत्युक्ते वयं जानीमः फैन् इति, परन्तु इत्यस्य आशयः असाधुशब्दात् तत्र अर्थबोधः जातः इति न। असाधुशब्दात् साधुशब्दस्मरणेन अर्थबोधः भवति, न तु साक्षात् असाधुशब्दात् अर्थबोधः भवति इति। तत् केवलं किमस्ति, अव्यक्तमस्ति। शब्दानां अस्माकं किमस्ति, एक ज्ञानमस्ति इति कृत्वा ततः तस्य अर्थबोधः भवति इत्यर्थः। इत्युक्ते अपभ्रंशेभ्यः साधुशब्दज्ञानं
कथं भवति इत्यस्य अग्रिमा कारिका तत्र उच्यते, पठामः। अम्बाम्बेति यथा बालः अम्बाम्बेति यथा बालः शिक्षमाणः प्रभाषते शिक्षमाणः प्रभाषते अव्यक्तं तद्विदां तेन अव्यक्तं तद्विदां तेन व्यक्ते भवति निर्णयः। ते भवति निर्णयः। पुनरेकवारम्। अम्बाम्बेति यथा बालः अम्बाम्बेति यथा बालः शिक्षमाणः प्रभाषते शिक्षमाणः प्रभाषते अव्यक्तं तद्विदां तेन अव्यक्तं तद्विदां तेन व्यक्ते भवति निर्णयः। व्यक्ते भवति निर्णयः। तत्र एवमस्ति, अम्बाम्बेति यथा बालः शिक्षमाणः प्रभाषते अव्यक्तं तद्विदां तेन व्यक्ते भवति निर्णयः। तत्र कारिकायाः पदच्छेदः। अम्बाम्बेति यथा बालः शिक्षमाणः प्रभाषते अव्यक्तं तद्विदां तेन व्यक्ते भवति निर्णयः इति अस्ति। तत्र एवमस्ति, यथा अम्बा अम्बा इति वक्तुमिच्छति बालकः शिशुः, अव्यक्तं प्रभाषते। यथा बालः यथा अम्बाम्बेति अव्यक्तं प्रभाषते, अम्बाम्बेति अव्यक्तं प्रभाषते। तत्र अम्बाम्बा इति अव्यक्तं वदति कोऽपि, बालकः शिशुः बाबा इति किमपि अव्यक्तरूपेण उच्चारणं करोति। किन्तु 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 इति तत्र नास्ति, तदस्माभिः वचनीयं। किन्तु तद्विदां, तद् ये शृण्वन्ति, ये जनाः, तद् यथा अम्बाम्बेति शिक्षमाणः बालः, तदपि अस्ति शिक्षमाणः बालः। शिक्षमाणः बालः इत्युक्ते कः अर्थः? यदा आरम्भे शिशुः, यदा इदानीमेव भाषाशिक्षणम् आरब्धमस्ति बाल्यावस्थायां शिशुः। यथा अम्बाम्बेति शिक्षमाणः बालः अव्यक्तं प्रभाषते, अव्यक्तं किमपि किमपि वदति, बाबा इत्यादि किमपि। तद्विदां, तद्विदां, तत्र तद्विदाम् इत्युक्ते अव्यक्तप्रकृतिं व्यक्तं जानताम् इत्यर्थः। तत्र लिखितमस्ति अव्यक्तप्रकृतिं व्यक्तं जानताम्। अर्थात् ये जनाः तेषाम् अव्यक्तोच्चारणस्य व्यक्तरूपेण ते जानन्ति, ते किं कुर्वन्ति? ते व्यक्ते स्पष्ट अम्बा इत्यत्र निर्णयः भवति, तत्र व्यक्ते निर्णयः भवति। अम्बा अम्बा इति वक्तुं शिशुः इच्छति, परन्तु तस्य अशिक्षितम् अस्ति, शिक्षमाणः अस्ति इति कृत्वा सः बा बा इति किमपि उच्चारणं करोति। परन्तु तस्य शैलीं ये जानन्ति ते बा बा इति अव्यक्तोच्चारणात् अम्बा अम्बा इति तत्र निर्णयं करोति। अर्थात् एषः तदेव वदति इति तेषां निर्णयः भवति इत्याशयः। तर्हि अव्यक्त व्यक्ते निर्णयः भवति। तद्विदां व्यक्ते, व्यक्ते इत्युक्ते स्पष्ट अम्बा शब्दे निर्णयः भवति, अवधारणं भवति इत्यर्थः। तत्र निर्णयो भवति, साधुविषयकं ज्ञानं भवति इत्यर्थः। तदेव यथा अम्बाम्बेति शिक्षमाणः बालः अव्यक्तं प्रभाषते तद्विदाम् अव्यक्तप्रकृतिं
व्यक्तं जानतां तेन अव्यक्तेन व्यक्ते अव्यक्तेन असाधुशब्देन व्यक्ते साधौ निर्णयः साधु विषयकं ज्ञानं भवति इत्यर्थः। तर्हि अव्यक्त शब्द ज्ञान पूर्वक व्यक्त शब्द ज्ञानात् बोधः इत्यर्थः। अर्थात अव्यक्त शब्द ज्ञान पूर्वकम् अव्यक्त ज्ञान शब्द पूर्वकं वयं पूर्वं तत् पूर्वकं किं भवति व्यक्त शब्द ज्ञानात् बोधः। अर्थात अव्यक्त ज्ञानं अव्यक्त शब्दं शृणोति, अव्यक्त शब्द श्रवणानन्तरं व्यक्त शब्दस्य स्मरणं भवति, व्यक्त शब्दस्य स्मरणात् तस्य बोधः भवति, व्यक्त शब्दस्य ज्ञानं भवति। अव्यक्त शब्दः अव्यक्त शब्दस्य श्रवणं तेन व्यक्त शब्दस्य ज्ञानं तस्मात् अर्थबोधः भवति इति तत्र एकं दृष्टान्तम् आचार्येण अत्र प्रतिपादितमस्ति एतस्मिन् विषये। तर्हि अत्र यथा अम्बाम्बेति अव्यक्तं प्रभाषते किन्तु तद्वितां व्यक्ते यथा अम्बाम्बेति शिक्षमाणः बालः प्रभाषते अव्यक्तं प्रभाषते किन्तु तद्वितां व्यक्ते निर्णयः भवति इति अन्वयः। पुनरेकवारं वदामि, यथा अम्बाम्बेति शिक्षमाणः बालः अव्यक्तं प्रभाषते तद्विदां किन्तु तद्विदां व्यक्ते निर्णयः साधौ निर्णयः साधु विषयकं ज्ञानं भवति इत्यर्थः। इति 250-100तमा कारिका। पठामः एकवारम्। अम्बाम्बेति यथा बालः अम्बाम्बेति यथा बालः शिक्षमाणः प्रभाषते अव्यक्तं तद्विदां तेन व्यक्ते भवति निर्णयः। अस्तु, तर्हि वयम् अत्र इदानीं तिष्ठामः।